ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 16 श्लोका 8। दृष्ट्वा उर्वशीं दृष्ट्वा उर्वशीं दृष्ट्वोर्वशीं दृष्ट्वोर्वशीं तव कथां च निशम्य तव कथां च निशम्य शक्रः शक्रः दृष्ट्वोर्वशीं तव कथां च निशम्य शक्रः दृष्ट्वोर्वशीं तव कथां च निशम्य शक्रः पर्याकुलः अजनी पर्याकुलः अजनी पर्याकुलोजनी पर्याकुलोजनी भवत् महिमा अवमर्शात् भवत् महिमा अवमर्शात् भवन् महिमावमर्शात् भवन् महिमावमर्शात् पर्याकुलोजनि भवन् महिमावमर्शात् पर्याकुलोजनि भवन् महिमावमर्शात् दृष्ट्वोर्वशीं तव कथां च निशम्य शक्रः पर्याकुलोजनि भवन् महिमावमर्शात् दृष्ट्वोर्वशीं तव कथां च निशम्य शक्रः पर्याकुलोजनि भवन् महिमावमर्शात् एवं प्रशान्त प्रशान्त रमणीयतर रमणीयतर अवतारात् अवतारात् एवं प्रशान्त रमणीय तरावतारात् एवं प्रशान्त रमणीय तरावतारात् त्वक्तः अधिकः त्वक्तः अधिकः त्वक्तोऽधिको त्वक्तोऽधिको वरद वरद कृष्णतनुः त्वम् एव कृष्णतनुः त्वम् एव कृष्णतनुस्त्वमेव कृष्णतनुस्त्वमेव त्वक्तोऽधिको वरद कृष्णतनुस्त्वमेव त्वक्तोऽधिको वरद कृष्णतनुस्त्वमेव एवं प्रशान्तरमणीयतरावतारात् त्वक्तोऽधिको वरद कृष्णतनुस्त्वमेव एवं प्रशान्तरमणीयतरावतारात् त्वक्तोऽधिको वरद कृष्णतनुस्त्वमेव दृष्ट्वोर्वशीं तव कथां च निशम्य शक्रः पर्याकुलोजनि भवन् महिमावमर्शात् दृष्ट्वोर्वशीं तव कथां च निशम्य शक्रः पर्याकुलोजनि भवन् महिमावमर्शात् एवं प्रशान्तरमणीयतरावतारात् त्वक्तोऽधिको वरद कृष्णतनुस्त्वमेव एवं प्रशान्तरमणीयतरावतारात् त्वक्तोऽधिको वरद कृष्णतनुस्त्वमेव दृष्ट्वोर्वशीं तव कथां च निशम्य चक्रः पर्याकुलोजनि भवन् महिमावमर्शात् एवं प्रशान्तरमणीयतरावतारात् त्वक्तोऽधिको वरद कृष्णतनुस्त्वमेव दृष्ट्वोर्वशीं तव कथां च निशम्य शक्रः पर्याकुलोजनि भवन् महिमावमर्शात् एवं प्रशान्तरमणीयतरावतारात् त्वक्तोऽधिको वरद कृष्णतनुस्त्वमेव दृष्ट्वोर्वशीं तव कथां च निशम्य शक्रः पर्याकुलोजनि भवन् महिमावमर्शात् एवं प्रशान्तरमणीयतरावतारात् त्वक्तोऽधिको वरद कृष्णतनुस्त्वमेव